संगधे आप्यायस्वमनिन्दमसोमविश्वाभिरोतिभिः भवानः सप्रधस्तमः सपरिवारसमेत सीतारामचन्द्रस्वामिने नमो नमः। क्षीरेण स्तमयामि क्षीरस्नानानन्तरो दधिस्नानो ॐ दधिक्रावण्णाकारसञ्जिष्णोरस्वस्य वादिनः सुरभिनो मुखाकरत्प्रणहायोगुंजदारिणत शुक्रमदित्योतिरधिदेवो वस्सविदोत्पुनः त्वच्छिद्रेण पवित्रेण पदो सूर्यस्य रश्मिभिः पदो सूर्यस्य रश्मिभिः मधुमादारदायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्द्वोषधीः मधुनक्तमुदोरति मधुमत्पार्थिवमूरजः मधुद्योरस्तनः पिता मधुमान्नो वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुना स्नपयामि स्वादुपवस्पतिव्याज जन्मने स्वादरिन्द्राय स्वहमेतनाम्ने स्वादर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमागुमदाभ्यः शर्करया स्नपयामि ॐ स्वादुपवस्पतिव्याज जन्मने स्वादरिन्द्राय स्वहमेतनाम्ने स्वादर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमागुमदाभ्यः ॐ शर्करा भवन्तच्छर्कराणागोशर्करत्वं वज्रो वै शर्कराः पदनग्नर्यच्छर्करा भरद्यं वरविणोदवज्रे नैवास्मै पडोन्परिगृह्णाद तस्मात् वज्रेण पशवः प्रगृह्यत तस्मात् शैरानस्ते गतो न पहरते दत्ताभिः पशुकामस्य
सत्यनिष्ठब्दजाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येणानः यदन्नेनाधिरोहति एतावानस्य महिमा अतोऽध्यायापुश्च पूर्णः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वमुदयत्पूर्णः पादस्येह भवात्मनः ततो विष्णुं यक्रामद साधनारचने अभि तस्मात् विराटजायत विराटोऽधिपूरुणः सुजातोऽस्य दृश्यते तस्यात् भूमिमथो परः यत्पुरुषेण हविषा देवायज्ञमतं वद वसन्तास्यादेदाद्यम् ग्रीष्मयित्वः शरद्भविः सप्तास्यादन्वनिधयः त्रिसप्ततमिधः कृताः देवायज्ञं तन्वानाः अभद्रन् पुरुषं पशुं तं यज्ञं बलिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवायुगन्ध साध्यारुणयस्तले तस्मात् यज्ञात् सर्वहुतः संहृतं वृषदाद्यम् पदोपस्तावश्चक्रेवारज्ञानान् आरण्यान् ग्राम्यास्तले तस्मात् यज्ञात् सर्वहुतः अर्धस्तावानिजज्ञरे छन्दापुंसजज्ञरे तस्मात् यजस्तस्मादजायत तस्मादस्माजायन्त एकेनो भयाततः गावो हजज्ञरे तस्मात् तस्माज्जाता जावयः यत्पुरुषं यदधः तथैधा व्यकल्पयन् सुखङ्गिमस्य गौ बाहो कापूरो बाधा उच्यते ब्राह्मणास्य मुखमादयेत बाहुरादिन्यः कृतः पूरो तदस्य यत्वैष्यः पद्भ्यां शूद्रो जायते चन्द्रमामनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्याधेरन्तरिक्षम् ज्येष्ठोद्योत्सववर्तते पद्भ्यां भूमिर्दिशश्रोत्रान् तथा लोकागुणकल्पयन् वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णो नमरस्तु बाले सर्वाणि रूपाणि विविध्यधीनः नामानि कृत्वाभिवदन् यदास्ते दादा पुरस्ताद्यमुदाजहार शक्रः प्रविद्वान् मृगसस्य दस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाद विद्यते यज्ञेन यज्ञमयनं तदेवाः तानि धर्माणि प्रथमान्यासन् तेहनागं महिमानस्पदन्ते यत्र पूर्वेदाभ्याः सन्ति देवाः अध्र्यस्कम्भोदः पृथिव्यैरथाच्च विश्वकर्मणस्तमवर्तदाधि तस्य त्वस्ता विदधद्रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णो नमनः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीनाः परिजानन्ति योनिम् परेतेनां पदमिच्छन्ति मेधतः
यो देवेभ्यः दपति यो